प्रहार्ते श्वेत वराह कल्पे वैवस्वता मन्वन्तरे कलियुगे प्रथम आदे जम्भो दीपे भरत वर्षे भरत खण्डे अस्मिन् वर्तमानेन व्यवहारिक चान्द्र मानेन अस्य प्रभवादि पुष्टि संवत्सराणां मध्ये श्रीवतो मंगलकरा विश्वावसुनाम संवत्सरे दक्षिणायनायां शुभदितो वासरः वासरस्तु एतत् स्थिरवासर वित्तायां शुभनक्षत्र शुभयोग शुभकर्ण एवं गुण विशेषण विशिष्टायां अस्यां शुभदितो मम सुपार्थ समस्त दुरित अक्षय द्वारा श्री परमेश्वर श्रीचक्रम श्री वरसिद्धि विनायक स्वामी देवता सहित नवग्रह देवता मुख्यस्थ नवग्रह देवता प्रतिष्ठापना पूर्वक ఏదో గ్రామోత్సవ ప్రార్థన చేసుకునేసి ఆ గణపతి పాదాల దగ్గర అర్చన లేక అందరూ నమస్కారం చేసుకున్నాం. ఓం నమః మహాకాయ గౌరవ ప్రభా నిర్విఘ్నం గురుమే దేవాదో రాజ్యాదో నమో రాధపదే నమో గణపతే నమో ప్రబోధయ నమో మోదాయ గ్రంథాయ విఘ్ననాశనే శివసుతాయ శ్రీ వరమూర్తయ నమః మహాగణాధిపతయ నమః దత్తాత్రేయం సమర్పయామి. संबोधनाय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमः दस्येन वर्तमान देवो याति पूनान् वत्सन्न अग्निं दोतं ब्रवीमः अस्य यज्ञस्य दुष्कृतां कद्रुद्राय प्रसेदते नीरुत्तमाय तवते वदेमशन्तमगं मृते दधिग्रामन्नकारिशं दिष्ट्वा रस्वस्सवाजनः सुरभिनो मुखकरत्रणायोग सितारिषद आयोगं सितारिषद स्तवयामि ॐ मधो वातारुतायत मधुक्षरन्ति हिन्दवः मधुर्घावो भवन्तु नः मधुर्घावो भवन्तु नः समूढवस्य भागं दुरगन्धद्वारान् दुरादृशां तपस्वाङ्करेशने ईश्वरे गुन्द्रभूतानन्दोक्वये श्रिया इति गन्धोदकेन स्तपयामि. नमः शम्भवे नमः नमस्ते रुद्रमन्यभवतो दशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः.